ॐ श्री गणेशाय नमः। श्री हनुमते नमः। संकष्टमोचन हनुमानाष्टकम्। ततः स तुलसीदासः सस्मार रघुनन्दनम्। हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रसहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः। महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः। सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनम्। हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः। रामचन्द्रसहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः। महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः। श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं। यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया। दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं। रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज। कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः। सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा। त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनम्। हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः।
रामचन्द्रसहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु। येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना। यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु। रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम्। ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात्। ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम्। धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम। ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव। लक्ष्मणे निहते भूमौ
नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे
तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा त्रिवारं पठनेत् शीघ्रं नरो मुच्येत सङ्कटात् ततः स तुलसीदासः सस्मार रघुनन्दनं हनुमन्तं तत्पुरस्तात् तुष्टावभक्तरक्षणम् धनुर्बाणधरो वीरः सीतालक्ष्मणसंयुतः रामचन्द्रसहायो मां किं करिष्यत्युयं मम ॐ हनुमानञ्जनीसूनो वायुपुत्रो महाबलः महालाङ्गूलनिक्षेपैर्निहताखिलराक्षसाः श्रीरामहृदयानन्द विपत्तौ शरणं तव लक्ष्मणे निहते भूमौ नीत्वा द्रोणाचलं युतं यया जीवितवानाद्य ताशक्तिं प्रकटीं कुरु येन लङ्केश्वरो वीरो निशङ्कः विजितस्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयाधुना यया लङ्कां प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणान्तःपुरेत्युग्रे तां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्नस्त्वं शरणं तव रक्ष माम् इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितं फलम् ग्रहभूतार्दिते घोरे रणे राजभयेऽथवा
त्रिवारं पठनेत् शीघ्रं नरो मुच्येत संकटात्।